देव मृत्विजम् होतारम् रत्नधातवम् ओम शेतोर्जे द्वावायवस्तद्देवो वस्तविता प्रार्पयतु श्रेष्ठतमाय कर्मणे ओम अग्न आयाय वीतये ए घृणानो हव्यदातये इहोता सस्य बर्हिषि ओम शन्नो देवीरभिष्टये ते आपो भवन्तु पीतये शम्योरभिस्त्रवन्तु नः ओम मयमिदं दुग्धस्नानीयं दधिस्नानीयं शक्करस्नानीयं सर्वदेवदेवी स्वरूपाय श्रीरामकृष्णाय नमः ओम मयं ह्रीमिदं स्नानीयं सर्वदेवदेवी स्वरूपाय मधुस्नानीयं सर्वदेवदेवी स्वरूपाय श्रीरामकृष्णाय निवेदयामि ओम मयमिदं घृतस्नानीयं सर्वदेवदेवी स्वरूपाय श्रीरामकृष्णाय निवेदयामि ओम मयमिदं स्नानीयं सर्वदेवदेवी स्वरूपाय मुसेयंडि ओम मयमिदं स्नानीयं सर्वदेवदेवी स्वरूपाय श्रीरामकृष्णाय नमः ओम नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णु प्रचोदयात् ओम तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्र प्रचोदयात् ओम कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गि प्रचोदयात् ओम महादेवाय विद्महे विष्णुपत्नी धीमहि तन्नो लक्ष्मी प्रचोदयात् ओम भवतारिणी च विद्महे पराशक्ति च धीमहि तन्नो काली प्रचोदयात् ओम मयमिदं स्नानीयं सर्वदेवदेवी स्वरूपाय श्रीरामकृष्णाय नमः ये रामकृष्ण ओम जय राम ओम मयमेष गंधः सर्वदेवदेवी स्वरूपाय श्रीरामकृष्णाय नमः ओम मयम भ्रीमेष गंधः सर्वदेवदेवी स्वरूपाय श्रीरामकृष्णाय नमः ओम ऐं भ्रीं येष वस्त्रः सर्वदेवदेवी स्वरूपाय श्रीरामकृष्णाय नमः सर्वदेवदेवी स्वरूपिण्ये श्री शारदादेवे नमः श्रीमद्विवेकानन्दगुरवे नमः भवतारिणी कालिकादेव्यै नमः ओम ऐं भ्रीमिदं वस्त्रं सर्वदेवदेवी स्वरूपाय श्रीरामकृष्णाय श्री शारदादेव्या श्रीविवेकानन्दगुरवे निवेदयामि ముగ్గురువి ముగ్గురు చోట్ల పెట్టేసి ఎవరన్నా నమః శివాయ ఇదం సచందన బిల్వపత్రం సర్వదేవదేవీ స్వరూపాయ శ్రీరామకృష్ణాయ నమో నమః శివాయ గురవే నమః శివరామకృష్ణాయ నమః ఓం నమో రామకృష్ణాయ శివాయ గురవే రామకృష్ణాయ నమః